त्रिलोकादि स्त्रीशक्ति सस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः। चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्विध वचो ब्रूति परिभ्रूति प्रवर्तकः। चतुर्थी पूजन प्रीतश्चतुर्थी तिथि सम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चस्य पञ्चकृत्यकृत्। पञ्चधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चतालः पञ्चकारः पञ्चप्राणवभावितः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्ष्य प्रियः पञ्चबाणः पञ्चशिवात्मकः। षट्कोणपीठ षट्चक्रधाम षड्ग्रन्थिभेदकः। षडध्वध्वान्तविध्वंसी षडङ्गुल महाद्रदः। षण्मुख षण्मुख भ्राता षट्शक्ति परिवारितः। षड्वैरिवर्ग विध्वंसी षडूर्मि भयभञ्जनः। षट्तर्क दूर षट्कर्म निरतः षड्रसाश्रयः। सप्तमातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तशक्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः। सप्तछन्दोनिधि सप्तहोता सप्तस्वराश्रयः। सप्ताब्धिकेलिकासारः सप्तमातृनिसेवितः। सप्तछन्दो मोदनादः सप्तछन्दो मखप्रभुः। अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम्। अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः। अष्टशक्तिसमृद्धश्रीरष्टैश्वर्यप्रदायक। अष्टपीठोपपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः। नवनागासनाध्यासी नवनिध्यनुशासिता। नवद्वारपुराधारो नवधारनिकेतनः। नवनारायणस्तुत्यो नवदुर्गानिषेवितः। नवनाथ महानाथो नवनागविभूषणः। नवरत्नविचित्राङ्गो नवशक्तिशिरोधृत्। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षर महामन्त्री दशशाव्यापि विग्रहः। एकादशादिभिरुद्रैस्तुत एकादशाक्षरः। द्वादशो दण्डदोर्दण्डो द्वादशान्तनिकेतनः। त्रयोदशाभिधा भिन्न विश्वदेवाधिदैवतम्। चतुर्दशेन्द्रवरदश्चतुर्दश मनुप्रभुः। चतुर्दशादिविद्याढ्यश्चतुर्दश जगत्प्रभुः। साम पञ्चदशः पञ्चदशी शीतांशु निर्मलः। षोडशाधारनिलयः षोडश स्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। कला सप्तदशी सप्तदशः सप्तादशाक्षरः। अष्टादश द्वीपपतिरष्टादश पुराणकृत्। अष्टादशौषधि सृष्टिरष्टादश विधिस्मृतः। अष्टादश लिपि व्यष्टि समष्टि ज्ञानकोविदः। एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः। चतुर्विंशति तत्त्वात्मा पञ्चविंशाख्य पुरुषः। सप्तविंशति तारेशः सप्तविंशति योगकृत्। द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः। षट्त्रिंशत्तत्त्वसम्भूतिरष्टात्रिंशत्कलातनुः। नवदेकोनपञ्चाशन्मरुद्वर्गनिरर्खलः। पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः। पञ्चाशद्विष्णुशक्तिशः पञ्चाशन्मातृकालयः। द्विपञ्चाशद्वपुः श्रेणी त्रिषष्ट्यक्षरसंशयः। चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः। चतुष्षष्टि महासिद्ध योगिनी वृन्दवन्दितः। अष्टषष्टि महातीर्थ क्षत्रभैरवभावनः। चतुर्नवति मन्त्रात्मा षण्णवत्यधिकप्रभुः। शतानन्दः शतधृतिः शतपत्रायते क्षणः। शतानीकः शतमखः शतधारावरायुधः। सहस्रपत्रनील। सहस्रफणभूषणः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सहस्रनाम संस्तुत्य सहस्राक्ष बलापः दशसाहस्रफणभृत्फणिराजकृताशनः 88 सहस्राद्य महर्षिस्तोत्रयन्त्रितः लक्ष्याधीश प्रियाधारो लक्ष्याधार मनोमयः चतुर्लक्ष्य जप प्रीतश्चतुर्लक्ष्य प्रकाशितः 84 लक्षाणां जीवानां देह संस्थितः कोटिसूर्य प्रतिकाशः कोटिचन्द्रांशु निर्मलः शिवाभवाधुश्च कोटि विनायक धुरन्धरः सप्तकोटि महामन्त्र मन्त्रितावयवद्युतिः 33 कोटि सुरश्रेणी प्रणत पादुकः।